శ్రియకాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం శ్రీవేంకట నివాసాయ శ్రీనివాసాయ తే నమః. హరి ఓం. శ్రీ గోవింద గోవింద గోవింద. అస్య శ్రీ భగవతో మహాపురుషస్య మహావిష్ణోః ఆజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయపరార్థే శ్వేతవరాహకల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భారతవర్షే భరతఖండే శకాబ్దే మేరోః దక్షిణే పార్శ్వే అస్మిన్ వర్తమానే వ్యావహారిక శ్రీ ఆదివరాహ క్షేత్రే వెంకటాచలే అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రియఃపతేః పురుషోత్తమస్య శ్రీభూమి నీలాసమేతస్య శ్రీ శ్రీనివాసస్వామినః కళ్యాణోత్సవం కర్మాంగం మమ. గృహస్థులు వారి యొక్క గోత్రాన్ని మనసులో స్మరించుకోండి. వారి పేరు, ధర్మపత్ని పేరు, కుటుంబ సభ్యుల పేర్లు, అందరి పేర్లు మనసులో స్మరించుకుంటూ వారి వారి కోరికలని ప్రార్థనని స్వామివారికి విన్నవించుకోవాల్సింది. సహ కుటుంబానాం సహ పరివారాణాం సహ బాంధవానాం క్షేమస్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్యాణం అభివృద్ధ్యర్థం ఉత్తరోత్తర కైంకర్యాణం అభివృద్ధ్యర్థం శ్రీ శ్రీనివాసస్వామి కరుణ కటాక్ష వీక్షణ పరిపూర్ణ సిద్ధ్యర్థం లోకక్షేమార్థం కళ్యాణోత్సవం ఆచార్యముఖేన అహం కారయిష్యే. సర్వం శ్రీనివాసార్పణమస్తు. తస్మై సమస్త వేదార్థ విదే విఘనసే నమః. ప్రతిస్మృతినిదే పూర్ణం శాస్త్రకల్లోల సంకులం విష్ణుభక్తిదకం శుద్ధం వందే శ్రీగుణోర్నవం. ప్రాణానాయమ్యాం ఓం భూః ఓం భువః ఓం స్వః ఓం మాః ఓం జనః ఓం దభః ఓం సత్యం ఓం దత్సోద్రవరేహిణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. ఓమాపో జ్యోతిరసామృతం బ్రహ్మ భూర్భువస్వరం. అస్యాం శుభతిథౌ అసదేవ దేవస్య భగవతో నారాయణస్య శ్రీయఃపదేవోత్తమస్య శ్రీభూనీలాసమేతస్య శ్రీ శ్రీనివాసస్వామినః వైవాహికోత్సక్రమాంగం స్థండిల పరిధి పరిస్నాది సర్వావృత్తం ద్రవశుద్ధత్తం శాంతత్వం
स पुण्यावाचकर्मरिष्यादं निर्विघ्नेन समाप्यर्थं विश्वक्सेनादनं तदङ्गपूर्वे कलशाराधनं करिष्ये। ओम धारा सप्तशमान् शेषु सरस्वरिभूर्देषु अभोविरह्णन् मदिपादेशे गुरुणां ताकं सुचरकं सुचर्मा इदमापस्वा शुतमा शान्ता शान्तमा शुभा शुतमा पोता पोतमा पुण्या पुण्यमा मेध्या मेध्यतमामतां दृशाः पोता ब्रह्म पवित्रेण पोता सूर्यसरस्वती आपो वायुगं सर्वं विश्वा भूतान्यावः प्राणावाप प्रजापो नमा भवदाप सम्राडापो विराडाप स्वराडाप छन्दाविश्वापो ज्योतिविश्वापो यजविश्वाप सत्यमाप सर्वा देवता भूर्भो स्वरापोम अस्मिन् कुम्भेङ्गासिद्धिरावाहयामि एते शतम्रणे सहस्रमिज्ञाः पाठाविदाः पुरुत्र तेभ्यो नन्द्रस्वतात् विष्णुर्विश्वे देवामुञ्चन्तमथ स्वस्त्या वरुणमावाहयामि बृहस्मावाहयामि रक्तामृतमावाहयामि यादस्मृतिमावाहयामि वरुणाय नमः वरुणस्येदमासनं वरुणाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाचूर्णं समर्पयामि एते प्रतस्त्रत्र्याभरण भवेतपुष्पगन्धधूपदीपालङ्कारार्थाः इमे अक्षताः सर्वोपचाराः सर्वतीर्थ्यालं पुण्यं पावनं सर्वकारणं विष्णुपादोद्भवं शुद्धं सर्वमङ्गलदायिना करिष्यवान् सकर्मणा निर्विघ्नेन समाप्यर्थं विश्वक्सेनाराधनं करिष्ये। विश्वक्सेनन्ददर्बाहुं शङ्खचक्रसमन्वितं याप्तिं सङ्केतं पुष्परथवाहनं पूर्वाषाढोद्भवं देवं दक्षिणाकमच्चेत् आग्नेयस्माद्दामेत्वाश्वेदात्तमेतोत्सम्भोः वैराजन्तस्तन्दत्तां प्रेक्षां दिशाविधानावनादि यामे स्थान्दान्तों भूः पद्मागान्मण्डले विश्वक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि तत्पत्नीं सूत्रवतीमावाहयामि वामेज्यामावाहयामि तत्पत्नी विश्वक्सेन सेदमासनं विश्वक्सेनाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाचमनं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि। विश्वक्सेन स्मृता राजा भगवान् सर्वकर्मणा तस्मान्यानुभासेता कर्मणान् विघ्नान्ति आरम्भे कर्मणान् पुष्टे विज्ञानान् प्रसमाप्य कुर्यात् सुप्रभातस्य विश्वक्सेन स पूजनं भगवद्प्रज्ञातः पुण्यः पुण्यां वाचयिष्ये। ओं वाचतां सुपुण्याहं करोमि कुरुष्वास्तप्रोक्षतमस्तु प्रजापति प्रेतां भगवान् प्रजापतिः शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्तु वायुतयः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्तु वायुतयः शुभानि वर्धन्तां वर्धतां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्तु वायुतयः शुभानि वर्धन्तां वर्धन्तां शुभानि। ॐ मतो देवाः वन्दनतो विष्णुचक्रमे पृथिव्या सप्तधाम्भिः इदं विष्णुचक्रमे त्रिधानि देवतं समूढमस्वागं सरे त्रीणि पदाचक्रमे विष्णुगोपादाभ्यः ततो धर्माणि धारयन्ने विष्णोः कर्माणि वसुदेतो आवृतानि वसुषि इन्द्रस्य जसखाः तद्विष्णोः परमं पदं सदा संसूर्यः दिवि वचिक्ष्णातुं तद्विप्रासो वन्यमोजार्ध्रवागं दस्वन्ते विष्णोऽद्यत्परं पदं द्रविणोदा द्रोणशस्त्रस्य द्रविणोदाश्चर्यस्य प्रगंसते द्रविणोदा वीरविदेशन्नो द्रविणोधारा आस्ति दीर्घमायुः यत्पुण्यं नक्षत्रं तद्वत्कर्वितोपविशं यदा वै सूर्यवदेति यत् नक्षत्रं नेति यावत् तत्सूर्यो गच्छेति यत्र धन्यं वस्येति तावत् गुरु तत्कारी स्यात् पुण्याः यवकृते। ओं भूवतिपुरोक्तमुष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्म अङ्गं स्थण्डितपरिदिप्रश्नः सुरोत्तन्त्रविशुद्धितं शान्तत्वं सपुण्यावाचर्मणि पुण्यां ब्रवन्तो अब्रवन्तु पुण्यां कर्मणोऽस्तु कर्मण पुण्यां ब्रवन्तो अब्रवन्तु पुण्यां कर्मणोऽस्तु कर्मण पुण्यां ब्रवन्तो अब्रवन्तु पुण्यां कर्मणोऽस्तु स्थिनेन्द्रोऽर्थस्वास्तिनः पूषाश्वेदाः स्वस्तिनस्तार्क्ष्वरिष्णेमि स्वस्तिनो बृहस्पतिः ददातु। ओं भूवतिपुरोक्तमुष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्म अङ्गं स्थण्डितपरिदिप्रश्नः सुरोत्तन्त्रविशुद्धितं शान्तत्वं सपुण्यावाचर्मणि स्वस्तिं ब्रवन्तो अब्रवन्तु कर्मणे स्वस्ति कर्मणस्तिं ब्रवन्तो अब्रवन्तु कर्मणे स्वस्ति कर्मणस्तिं ब्रवन्तो अब्रवन्तु कर्मणे स्वस्ति वृद्ध्यास्माभियनं संसिद्ध्यां तं देवं त्रिधेन्नोऽस्तु अनुराधान् हविषावृध्यन्तः शतं जीवेम सदस्वीराः। ओं भूवतिपुरोक्तमुष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्म अङ्गं स्थण्डितपरिदिप्रश्नः सुरोत्तन्त्रविशुद्धितं शान्तत्वं स पुण्यावाच्यं रुद्धिं ब्रवन्तो अभ्रन्तु कर्मरुद्धतां कर्मरुद्धिं ब्रवन्तो अभ्रन्तु कर्मरुद्धतां कर्मरुद्धिं ब्रवन्तो अभ्रन्तु कर्मरुद्धतां वृद्धिः समृद्धिः पुण्यासमृद्धिः आपोष्टामयभोस्थानम् ऊर्जितादनां महेरण शिक्षे योपस्वदमोर्धस्तस्य भार्यतेनः पुष्टिरिमात्रः तस्मारङ्गमापो शिक्ष्या जनुधा आपो जनेथाजनः हिरण्यवर्णाश्च पावकायाः जातः कस्य भोजाः सुन्दरः अग्निया गर्भं दद्रविरूपास्तानापसृग्स्योना भवन्तु पवमानस्वर्जनः पवित्रेण विचर्षणिः यः पोता समनात्मा पुनन्तु महादेवजनाः पुनन्तु मनवोधिया पुनन्तु विश्वायवः जातवेदः पवित्रवते पवित्रेण पुनाहिमा शुक्रेण देवविद्यते अग्ने कृत्वा वृणु येन देवाः पवित्रेण आत्मानं प्रति सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मां प्राजापत्यं पवित्रं यतोऽद्यां गम्भीरण्यं तेन ब्रह्मविदावयं भूतं ब्रह्म पुनीमहे इन्द्रस्वनीते सहमाप्नातु सोमस्वस्त्यावृणसमीक्षाः यमो राजाः प्रमणाभिः पुनात्मा जातवेदामूर्जयन्त्वाप्नातु तच्छयोरावृणीमहे गातिं यज्ञाय गातिं यज्ञवतीये दैवीः स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जगातुभीषणं षण्णोऽस्तुतिपदेः षण्चतुष्पदे। ओं शान्तिः शान्तिः शान्तिः।
प्राच्याहान्ति देवार्तिरामार्जयन्तां दक्षिणायान्ति श्मशाः पितरामार्जयन्तां प्रदीक्षान्ति गृहाः पशुमार्जयन्ताम् उदीहीत्यान्ति शाभो वनस्पतिमार्जयन्ताम् ऊर्ध्वायाहामिति यज्ञः संवत्सरो यज्ञमतिर्मार्जयन्ताम् मधोदरादरे नागेभ्यो मार्जयन्ताम् अनोरणीयान् महतां हीयानात्मा गुहायां नीतोऽस्यन्तोः तमः कथं पश्यति वीतशोको धातुप्रसादान् महिमानमीशम् वास्तोहास्पदे प्रजानि यस्मान् स्वाविशोनमिव भवानः यत्ते महे प्रजन्नो शश्वस्य नेद्यपदे शञ्चतुष्पदे वास्तोहास्पदे शग्मया सदा ते सक्षेमे शरण्यागात्मत्याः आवक्षेमते वृन्नो यूयं पादस्वस्तविस्सधानः अमीवः वास्तोहास्पदे विश्वारूपाण्या विशन्ने सखा सेवयेधिनः अनोरणीयान् महतं हीयानात्मा गुहायानि दास्यन्तः तमः कथं पश्यति वीतशोको धातुप्रसादान् महिमानमीशम् सप्तः प्राणाः प्रभवन् सप्ताः सप्तास्य समिदः सप्तजिह्वाः सप्त इमे लोकाय चरन्ति प्राणा गुहास्यां निहिताः सप्त सप्त अतः समुद्रागिरियः सर्वे सान्दन्ते सिन्धवः सर्वरूपाः अतश्च विश्वावोषधयो रसाश्च तेनेषु भूततिष्ठत्यन्तरात्मा ब्रह्मा देवानां पदवीः कवीनां ऋषिर्विप्राणां वैश्वो मृगाणां सेनोगृध्राणागुस्सैतर्वणानागुस्सोमः पवित्रमत्येदरेपन्ने वरुणान्मः शिक्षणान्मः पुनः पाद्याचं सर्पयामि वरुणान्मः शिक्षणार्थापासा गुडाभरण्येदयान् ताम्बूलं सर्पयामि सुवर्णपुष्पदक्षिणां समर्पयामि शोभनार्थं क्षमाय पुनरागमनाय च ओम षण्णोन् धत्तान्तं सौर्चार्तां स्वयं भरग्रें तें ताय नागराजमावाहयामि सास्येशमावाहयामि शेषमावाहयामि अनन्तमावाहयामि परिसरदेवताभ्यो नमः। इदमासनम् इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाज्यं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि।
हरि ओम स्वस्ति नः वेदां विश्वनाभः स्वस्ति देवेन्द्रनरुणः स्वस्ति पूषां सरोदादनः स्वस्ति द्यावाः पृथिवी सुचेतनाः स्वस्तेः वायुं बभ्रामहे सोमं स्वस्ति भुवनस्य स्पतिः बृहस्पतिं सर्वगणं स्वस्तेः स्वस्ति आदित्यासोः वन्दनः विश्वेः देवानोः अद्य स्वस्तेः वैश्वानरोपसरग्निः स्वस्तेः देवाः वन्द्रभः स्वस्तेः स्वस्ति नः रुद्रः पात्तमसः स्वस्ति मित्रावरुणः स्वस्ति मध्यरेवती स्वस्तिरीन्द्रश्च अग्निश्च स्वस्ति नः इति कृधि स्वस्ति बन्धामनुचरेम सूर्या चन्द्रमसामिव पुनथताघ्नता जानता सङ्गमेमहि स्वस्तेनन्तार्क्षमृष्टनिं महद्भूतं वायुसं देवतानाम् असुरघ्नमिन्द्रसकं समत्सु बृहद्दिशोनावं वारुहेम अम्हों च माङ्गिरसञ्जयं च स्वस्त्यात्रेयं मनसादिताक्षं प्रेतपानिश्वरणं प्रपद्ये स्वस्तं बाधेष्वभयन्नोऽस्तु शुभगं शुभम्
ओम येतोन्मिन्द्रं स्वाहां शुद्धं शुद्धेन साम्नाः शुद्धैरुक्तैर्वाह रुद्धांशं शुद्धाशीर्वाहान् मोक्तु मयि देवाद्रेण माजन्ता मय्याशीरस्तु मयि देवहूति पूर्वैरिष्टास्याम तनुवासुवीराः महीजन्तव्यान् हव्याकूतिसत्यामनुसौम्ये अस्तु ये नोमानिगाहं कथमर्चनाहं विश्वे देवासो अधिभोजता मे उद्ध्वन्यमानमस्यामेध्यां पाप्मानं भजमानस्यन्तु शिवानस्सन्तु प्रजस्यन्नो माता पृथिवीतोकसाता जातवेद भुवनश्रेते हिञ्चतपसोज्य निश्चितैः अग्निमश्वद्धाधव्यवागं शमीगर्भार्जने अन्व्योमे अभूः गुदःपदिको गदयोन्रग्नि गुदै समिद्भोगनमस्यान्नं गुदः पुजस्वासहितो भवन्ति गतं पिबन्ति सुजया यक्षदेवान् आयुर्दाहाग्ने हविषोषाणो गुदःपदिको गदयोन्रेधि वरं पीत्वामचार्गव्यं पितेवत्रवृक्षदादिमम् उपावरोहजातवेदः पुनस्तं देवेभ्यो हव्यं मनप्रजानन् आयुः प्रजामुरिमस्मादे स्रदीति अनोद्रोणे ऐतेन मन्यस्वा अनुतेन मन्यस्वा सरस्तेन मन्यस्वा देशवितप्रसवा ब्रह्मजज्ञानं ब्रह्मप्रसाधिमस्रच वेनावः सबुद्ध्याप्मा स्विष्टा सश्चोन्मदस्वः ब्रह्माणमवायं प्रजापतिमवायं पितामहमवाहिरनिर्मावाहयामि ब्रह्मस्येदमासनं सोमो धेनुं सोमर्वन्तमा सोमो वीरं कर्मणि दातु साधन्यं थिगं सभयं पितृश्राणं रदादस्मै सोमावाहयामि ज्ञाङ्गमावाहयामि इन्दुमावाहयामि चन्द्रमावाहयामि सोमस्येदमासनं ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवताबध्यत्तन्नागसविषयजमानोऽस्तु सप्तर्षीणागं सुतां मित्रलोकस्तत्रयं यज्ञं यजमानच्छदेः ओं प्रोक्ष सोम प्रोक्षिष्यामि प्रोक्षयज्ञं देवताबध्यत्तन्नागसविषयजमानोऽस्तु सप्तर्षीणागं सुतां मित्रलोकस्तत्रयं यज्ञं यजमानच्छदेः ओं प्रोक्ष पवित्रेः स्तो वैष्णव्येस्तो यज्ञेः स्तो वायुभूतेस्तो विष्णोर्मनसा भूतेस्तो यज्ञस्य पावनेस्तः परसरस्य पवित्रेः स्तो वैष्णव्यो देवसोदपसपना त्वच्छिद्रेण पवित्रेण वसोत्सूर्यसरस्वरापो देवीरग्रे भोऽग्रिम् इमं यज्ञं नेताग्रे यज्ञपतिं दत्तैष्पाणनीतौ ततोर्ययुषमिन्द्रिणिध्वं पुत्रतोर्ये प्रोक्षितास्था विष्णवे नमः विष्णोऽस्तु पोषि दक्षिणतो विष्णोऽस्तु पोषि विष्णोऽस्तु दत्तां देवेभ्यो विष्णोऽस्तु पोषि ददासि घृतासि ध्रुवासि तारणासि वानस्पत्यो देवेभ्यः सन्दस्वा ब्रह्मण्णपः प्रणेष्यामि यजमानवादं यच्छा प्रणयज्ञं देवतावध्यतन्नागसविष्टे यजमानोऽस्तु सप्तर्षीणागं सुतां मित्रलोकस्तत्रिमं यज्ञं यजमानच्छदेः ओं प्रणय सोमापः प्रणेष्यामि यजमानवादं यच्छा प्रणयज्ञं देवतावध्यतन्नागसविष्टे यजमानोऽस्तु सप्तर्षीणागं सुतां मित्रलोकस्तत्रिमं यज्ञं यजमानच्छदेः ओं प्रणय दक्षप्रणतो ब्राह्मण तीर्थेन प्रजातिमवाहयं ब्रह्माणमवाहयं इन्द्रमवाहयं अग्निमवाहयं सोममवाहयं अग्निमवाहयं सोममवाहयामि अग्निशममवाहयं प्रजातिमवाहयं ब्रह्माणमवाहयं इन्द्रमवाहयं वसोनावाहयं मृतमवाहयं रुद्राणावाहयामि अपस्पृश्य ओं श्री महाविष्णुमवाहयं बृहस्पतिमवाहयं मित्रमवाहयं वरुणमवाहयं ऐतनमवाहयं विष्णुमवाहयामि भूषाणमवाहयं कक्षमवाहयामि कक्षदेवस्वामवाहयामि औपासने यज्ञमवाहयामि यज्ञदेश्वान् देवानावाहयामि सर्वदेवानावाहयामि आज्यभागे प्रजापतिष्ठनपान्द्राष्टनपाज्ञेष्ठनपा सोमाष्टनपामि अग्नेष्ठनपा सोमाष्टनपाग्नि सोमाहाभ्याण्डष्टनपामि प्रजापतिष्ठनपां ब्रह्मणेष्ठनपां इन्द्राष्टनपां वसुभ्योष्टनपां मरुद्भ्यो जुष्टनरपां रुद्रेभ्योष्टनरपामि अपस्पृश्या श्री महाविष्णुमेष्टनपां मित्राष्टनपां वरुणाष्टनपामि आदित्येभ्योष्टनपां सिभ्याण्डष्टनपां भूष्णेष्टनपां कक्षाष्टनपामि कक्षदेव सोमाष्टनपां औपासनज्ञाष्टनपां यज्ञदिष्वेभ्यो देवेभ्यो जुष्टनरपामि आज्यं त्रिपतिश्रयामि चरं त्रिपतिश्रयामि अग्ने ज्योतिषि समिधस्य स्वाहा अमृतं स्वारणमसि अन्तर्दं वृक्षान्तरतारातयः प्रतिष्ठारक्षप्रतिष्ठारातयः चिक्पतिस्वाप्ना त्वच्छद्रेण पवित्रेण वसो सूर्यस्तरस्मै स्वाहा वाक्पतिस्वाप्ना त्वच्छद्रेण पवित्रेण वसो सूर्यस्तरस्मै स्वाहा देवस्वासविदाप्ना त्वच्छद्रेण पवित्रेण वसो सूर्यस्तरस्मै स्वाहा मूलाग्राभ्यां स्पर्शयित्वा अध्यक्ष धेनु सन्तु इंद्राय नमः निरुते नमः वरुणाय नमः वायुवे नमः कुबेराय नमः ईशानाय नमः ब्रह्मणे नमः सोमाय नमः अग्ने नमः जातवेदसे नमः सहोसे नमः वीरप्रसे नमः पंक्तिरासे नमः विषत्प्रिये नमः वैश्वानराय नमः अग्निपुरुषाय नमः तेन मन्यस्वा नमतेन मन्यस्वा सरस्तेन मन्यस्वा देवसवितप्रसुवा षष्टिशतसहस्राणि समक्षमरुद्धमानया ऐन्तेत्म आत्माजाद्वेदस्तेनेद्वसवद्रजेत्वतेजास्मान् प्रजया पुष्पब्रह्मोत्सेनान्नाद्येन समेधयासि नोपासनाडुण्डे ब्रह्मन् समृद्धम् आधास्ति आधस्वा समेधे स्वाहा वायुव्यादाग्नेयान्तं प्रजापते स्वाहा निरित्यादेशानान्तम् इन्द्राय स्वाहा अग्ने स्वाहा सोमाय स्वाहा अग्नि सोमाभ्याग स्वाहा प्रजापते स्वाहा ब्रह्मणे स्वाहा इंद्राय स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा
औपापस्पृश्य ओं श्री महाविष्णुवे स्वाहा बृहस्पते स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा शिभ्याग स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षे सोमाय स्वाहा औपासनयज्ञाय स्वाहा यज्ञदिश्वेभ्यो देवेभ्य स्वाहा सर्वदेवेभ्य स्वाहा ओं भू स्वाहा ओं भो स्वाहा ओं सो स्वाहा ओं भूर्भो सो स्वाहा तेन नमस्ता नमते नमस्ता सरस्ते नमस्ता देवसहितप्रासावी ओं भूतिविरोत्तिष्ठायामस्यां श्रीनिवास स्वामिनः वैवाहिकोत्सर्माङ्गम् आघार होमान्ते सर्वमन्त्रमुपरि यातृणात् प्रायस्तात् सम्मतो दिवादिविष्णुं मोष्ये तेन निस्वा सरस्तेन निस्वा देवसविता प्रसवा ओं मतो देवाहुन्दतो विष्णुचक्रमे पृथिव्या सप्तधां विस्वाहा इदं विष्णुचक्रमे त्रिधानि देवदं समूढमस्वागं श्रे स्वाहा त्रीणि पदाचक्रमे विष्णुगोपादाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि पश्येतो आवृतानि विश्वसै इन्द्रस्य सखा स्वाहा तद्विष्णोः परमं पदं सदा प्रसंस्वर्यः दिवी वचक्षरातज्ञ स्वाहा तद्विप्रासो पुण्यवोजार्ध्रवागं दत्सविन्दते विष्णोर्यत्परमं पदज्ञ स्वाहा ओं भू स्वाहा ओं भो स्वाहा ओं सो स्वाहा ओं भूर्भुवः स्वाहा एते नमस्ताः हनुमते नमस्ताः सरस्वते नमस्ताः देवसविता प्रासावी దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే కన్నుల నిద్దురదేరా గక్కన మేలుకొని ఉన్నతి మొకాలు చూచేరొకరొకరు కన్నుల నిద్దురదీరా గగ్గన మేలుకొని ఉన్నతి ముఖాలు చూచేరొకరొకరు పన్నీరందియరే పావడలు నందియరే పన్నీరందియరే పావడలు నందియరే గన్నర కాళాంజి దగ్గర బట్టరే దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే నగవులు నగుకొంటా నంటున లేచి కూచుండి పొగి కురులు దిద్దేరు ఒకరొకరు నగవులు నగుకుంటా నంటున లేచి కూచుండి పొగి కురులు దిద్దేరు ఒకరొకరు తగనత్తాలు చూపరి తతితో బాగాలీయరే తగనత్తాలు చూపరి తతితో బాగాలీయరే మొగరు దేర కస్తూరి ఉండలీయరే దేవుడు దేవియునదే తెరదీయరే పూల దండలు తీసి
नारायमाणस्य महाजलौघस्य मध्ये परिभ्रमाणानाम् अनेककोटिब्रह्माण्डानां एकतमे पृथिव्यप्तेजो वायुवाकाशाहङ्कारमहदव्यक्ताख्य सप्तावरणेरावृते अस्मिन् महति ब्रह्माण्डे आधारशक्ति श्रीवराह गुर्मानन्ताष्टदिग्गजोपरि प्रतिष्ठितानाम् अतल वितल सुतन दल प्रदल महादल सादल तलातल सप्तपादाक्ष सप्तलोकानां मूर्धभागे भूलोक भोर्लोक सुवर्लोक महर्लोक जनालोक तपोलोक सप्तलोकाक्ष षल्लोकानां अधोभागे महानारायमाणस्य फणिराजस्य शेषस्य सहस्रफणामणिमण्डलमण्डिते ऐरावत पुण्डरीकवामनकुमुदाञ्जन पुष्पदन्त सार्वभौम सुप्रतीकाख्य अष्टदिग्दण्ड षण्डादण्डोत्तम्बिते अमरावती तेजोवती संयमनी रक्षावती सिन्धुमती गन्धवत्यलकावती यशोवती इत्यष्टदे उपरि विराजिते इन्द्राग्नेयमनिरिते वर्णवायु कुबेरीशानाख्याष्टलोकपालकपरिपालिते लोकालोकजलवलयिते लवणेक्षुसुरा सर्पितधिक्षीरशुद्धारकाख्य सप्तार्णवपरिवृते जम्बूप्लक्ष्यचक्रं च सागसान्मणिपुष्कराकाख्य सप्तद्वीपद्वीपते माहेन्द्रमलयसहदृष्टमदृष्टमद्विन्द्यपर्यात्राख्य सप्तकुलपर्वतविराजिते भारतकिं पुरुषहारीलावृतभद्राश्वकेतकमालकरमणककुर्वर्षाख्य नववर्षाणां मध्ये भरतवर्षे महासरोवराकार 50 विस्तीर्ण भूमण्डले लक्षयोजन विस्तीर्ण जम्बूद्वीपे दण्डकारण्ये प्रजापतिक्षेत्रे कर्मभूमौ अवन्ति कुरुक्षेत्रादि समभूमध्यरेखायाः पूर्वदिग्भागे श्री आदिवराहक्षेत्रे मम अनेकजन्मसु ह्य जन्मनि च एतक्षणपर्यन्तं बाल्ययौवनकौमारवार्धिकेषु रहतिप्रकाशे च आवृत्तनावृत्तमहापातकादि समस्तदुर्दक्षयार्थं दशपूर्वेषां दशापरेषां मत्वंशानां मातृवंशानां सर्वेषां पितॄणां कुम्भीपाकलोहितदामासङ्घातपकालसूत्रादि विदेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य तले सूर्यमण्डलपर्यन्तं कतराशेर्वर्षसहस्रावसाने एकैकतलापकृष्णक्रमेण सर्वराष्ट्रपकरसंहितकाले श्रीहरिलोके निवासिद्ध्यर्थं त्रिगुणीकृताग्निष्टोमत्रात्ताप्तोर्यामशान्तवनवाजपेयपौण्डरीकाश्वमेधारि शतक्रतपुण्यफलावात्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सारूप्य सामीप्य सायुज्य चतुर्विधमोक्षफलसिद्ध्यर्थं परव्यूहमन्तर्याम्यर्चावतारस्वरूपरूपैः भृग्वादिभिर्मन्मादिभिर्दिव्यवशिष्ठादिवित्तगृह कन्यादानकल्पोक्त कन्यादान महादानं करिष्ये अस्य श्रीमदादि नारायणस्य अनेककोटिब्रह्माण्डनायकस्य अनन्तकल्याणगुणगणगाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य शङ्खचक्रकलापद्माङ्कित कोटिसूर्यप्रकाशकस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैखानस अगमोक्तप्रकारेण आङ्गेरस बार्हस्पत्य भारद्वाज त्रयार्षे प्ररान्वित भारद्वाज गोत्रोद्भवस्य परव्यूहन्तर्यामि अचावतार रूपस्य श्री महाविष्णोः परब्रह्मणोर्नप्त्रे आङ्गेरस बार्हस्पत्य भारद्वाज त्रयार्षे प्ररान्वित भारद्वाज गोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृति स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणो ख्यातिवशादि उत्पत्तिस्थितिरे कारणभूतस्य श्री महाविष्णोः परवासुदेवशर्मणः पौत्राय आङ्गेरस बार्हस्पत्य भारद्वाज त्रयार्षे प्ररान्वित भारद्वाज गोत्रोद्भवस्य समस्त देवतागण निकुट मकुट मणिगण विजृम्भित पादारविन्दस्य श्री महाविष्णोः आदिनारायणशर्मणः पुत्राय आङ्गेरस बार्हस्पत्य भारद्वाज त्रयार्षे प्ररान्वित भारद्वाज गोत्रोद्भवाय भक्तलोक परिपालनाय किरीटहार केयूर दिव्याभरणभूषिताय कौस्तुभालङ्कृताय दिव्यपीताम्बरधराय निजावताराय स्वर्णगरुडवाहनारूढाय अचिन्त्य दिव्याद्भुत नित्ययवन स्वभावलावण्य तेजो रत्नाकराय अखिल शाखाध्यायिनो श्रवणनक्षत्रे मकररासु जाताय श्री श्रीनिवासस्वामी परब्रह्मणे वराय ऋग्यजस्सामधर्वण सकल वेदाध्यायिनीं भार्गवच्यवनाप्नुवाण और्वैदल पंचार्षे प्रवराणित भार्गवसगोत्रोद्भवीं सर्वालंकारवतीं सर्वांगना संसेवित पादारविन्दां श्री महाविष्णोः वक्षस्थल निवासिनीं अनन्तगुणात्मिकां भृगो संकल्पतनियां भार्गवीं उत्तर फल्गुनी नक्षत्रे कन्यारासु जातायां श्री श्रीदेवी नाम्नीं इमां कन्यां वृणीद्वमे दास्यामि ऋग्यजस्सामधर्मण सकल वेदाध्यायिनीं काश्यपावत्सारणे ध्रुवत्रयार्षे प्रराणित
కాశ్యపసుగోత్రోద్భవీం సర్వాలంకారవతీం సర్వాంగనా సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః అత్యంత మనోహరీం కశ్యప ప్రజాపతేః సంకల్పదనీయాం కాశ్యపీం రేవతీ నక్షత్రే మీనరాశో జాతాయాం శ్రీ భూదేవీ నామ్నీం ఇమాం కన్యాం వృణీత్వమే దాస్యామి. కన్యాం కనకసంపన్నాం కనకాభరణైరుదాం దాస్యాం విష్ణవే తుభ్యం బ్రహ్మలోకం జగీర్ష్య సాలంకృతాం మాం సాధ్వీం సుశీలాయ సుమేధసే ప్రేతోహం ప్రేక్షామి సర్వకామ్యార్థసిద్ధయే. విశ్వంభరా విశ్వరూపా సాద్గుణ్య సర్వదేవతాః ఇమాం కన్యాం ప్రదాస్యామి శ్రీనాథ కమలాపతిః. కన్యాదానసుముహూర్తోऽస్తి భవంతో మహాంతో న గృహ్ణन्तు సుముహూర్తోऽస్తు.
कुरुत अधः सीता सावित्री सुमङ्गलीर्यं वधूरिमागं समेतवस्यता सौभाग्यमत्वै दत्तायाधास्तं विपरेतन श्रिये जातश्रिय आनिर्याय श्रियम्बयोचरद्भ्यो ददाति श्रियम्बसानामृतत्तमायन् भवन्ति सत्या समिधां दद्रौः माङ्गल्यं तन्तुनानेन लोकरक्षणहेतवे कण्ठे भद्रां शुभगे रक्षत्वं भवनत्रयम् श्रीदेव्यै नमः माङ्गल्यधारणसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु प्रजापतिस्त्वामुखं राजानमसृजत तन्त्रयो वेद अन्वसृज्यन्त तान् हस्ते कुरुत अधा सीता सावित्री सुमङ्गलीर्यं वधूरिमागं समेतपश्यत सौभाग्यमत्वै दत्तायाधास्तं विपरेतन मेधिनी देवी वसुन्धरा स्यात् सुधा देवी वासवीः ब्रह्मवत्सः पितॄणां श्रोत्रं चक्षुर्मणः भूदेव्यै नमः माङ्गल्यधारणसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु చూడరే ఓ కరి అన్యోన్యము చూడరే సకలము నెరిగిన సరసులే వీరు ఓ కరి అన్యోన్యము చూడరే సకలము నెరిగిన సరసులే వీరు ఓ కరి అన్యోన్యము చూడరే చలి చంద్రముఖము సిరుల నాయకుడు కలువల కన్నుల కడుజూచే చలి చంద్రముఖము సిరుల నాయకుడు కలువల కన్నుల కడుజూచే చెలువ సూర్య తేజపు పతిని మరలా చెలువ సూర్య తేజపు పతిని మరలా జలజాక్షంబుల సతియును జూచే జలజాక్షంబుల సతియును జూచే ఓ కరి అన్యోన్యము చూడరే సకలము నెరిగిన సరసులే వీరు ఓ కరి అన్యోన్యము చూడరే తారని బింబాధరితో రమణుడు కోరి చిలుక పలుకుల పలికే ఇమామగ్నిస్త్రాతాంగారపత్యప్రాం చతుమతివాషాత్ తదైం రాజావరుణ్ మనధామధేగు స్త్రీపుత్రమహన్నరోధాత్ స్వాహ ఇమమే వర్ణసుదేహముద్వాచముడియా స్వాం వస్త్రాచకే స్వాహ
तत्त्वायां ब्रह्मणा वदमानस्दाशाः सेजमानोभिर्भिः अहेडमानो वर्णे हवोदर्शिं समान आयुः प्रमोषि स्वाहा तन्नोऽग्ने वरुणस्य विद्वान् देवसेडवयासिष्टाः यजुष्टा पण्डितमस्वहिजानो विश्वाद्वेषां सुप्रमुत्य स्वाहा तत्तन्नोऽग्ने मो भवति नेदुस्यास्यावसोऽभ्युष्टौ अवयक्षुणा वरुणमृणानो विहिमृडीं सुहोनेधि स्वाहा तमग्ने अयास्यासन्मनसा यतः अयासन् हव्यमूषे यानो देहि वे जग्गुस्वाहा ॐ भूस्वाहा ॐ भूस्वाहा ॐ स्वस्वाहा ॐ भूर्भुवस्वस्वाहा ऐतेन मुखस्थाः हनुमतेन मुखस्थाः सरस्तेन मुखस्थाः देवसवितप्रासावीः ॐ भूतिपुरोक्तिष्ठायां स्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं लाजहोमं होष्ये ऐतेन मुनिस्वा हनुमतेन मुनिस्वा सरस्तेन मुनिस्वा देवसवितप्रसवा इमां लाजान्ति आज्यमभिगार्य इमां लाजानावपामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरणमन्यताम् यन्नार्यवब्रूदे अग्नौ लाजानवपन्ति दीर्घायुरस्तरेपतिरेदन्तां ज्ञातयो मम स्वाहा उदाजुषा स्वायुषोदोहदेनागमृथेनोत्तर्जन्यस्य पुष्पेणोदस्थामृतागम् अनु विश्वावदत्तया विजं धारावदन्या इव अतिगाहेमहिद्दिशः इमां लाजानावपामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरणमन्यताम् यन्नार्यवब्रूदे अग्नौ लाजानवपन्ति दीर्घायुरस्तरेपतिरेधन्तां ज्ञातयो मम स्वाहा उदायुषा स्वायुषोदोहदेनागमृथेनोत्तर्जन्यस्य पुष्पेणोदस्थामृतागम् अनु विश्वावदत्तया विजं धाराधन्या इव अतिगाहेमहिद्दिशः इमां लाजानवपामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरणमन्यतां यन्नार्यवब्रूदे अग्नौ लाजानवपन्ति दीर्घायुरस्तरेपतिरेधन्तां ज्ञातयो मम स्वाहा उदायुषा स्वायुषोदोहदेनागमृथेनोत्तर्जन्यस्य पुष्पेणोदस्थामृतागम् अनु विश्वावदत्तया विजं धाराधन्या इव अतिगाहेमहिद्दिशः ॐ भूस्वाहा ॐ भूस्वाहा ॐ स्वस्वाहा ॐ भूर्भुवस्वस्वाहा ऐतेन मुखस्थाः हनुमतेन मुखस्थाः सरस्वतेन मुखस्थाः दिवसवितप्रासावीः ॐ भूतिपुरोक्तिष्ठायां स्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं लाजहोमान्ते सर्वमन्तर्व्यातरणात्तप्रायस्तात्थमतो देवादिवैष्णवं होष्ये ऐतेन मुनिस्वा हनुमतेन मुनिस्वा सरस्तेन मुनिस्वा देवसवितप्रसवा अतो देवान्तरतो विष्णुचक्रमे पृथिव्या सप्तधां विस्वाहा इदं विष्णुचक्रमे त्रेधानि देवतं समूढभस्वां श्रे स्वाहा त्रीणिपदाविचक्रमे विष्णुगोपादाभ्या तदधर्मान् धारयन् स्वाहा विष्णोः कर्माणि विसदेतोः वृदानुस्तेन्द्रस्य जसखा स्वाहा तद्विष्णोः परमं पदं सदा संसूर्यः दिवि वचक्षादग् स्वाहा तद्विप्रासो वन्यवोजाध्रुवागं दशविन्ददे विष्णोरित्रं पदग् स्वाहा ॐ भूस्वाहा ॐ भूस्वाहा ॐ सुस्वाहा ॐ भूर्भुवस्वस्वाहा इतेन मुखस्थाः हनुमतेन मुखस्थाः सरस्तेन मुखस्थाः देवसवितप्रासावीः ॐ भूतिपुरोक्तिष्ठायां स्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं कर्मसाफलसिद्धं वरिष्ठातन्त्रं करिष्ये ऐतेन मुनिस्वा हनुमतेन मुनिस्वा सरस्तेन मुनिस्वा देवसवितप्रसवा यतस्य कर्मणोत्तिरेदं विद्यानेन महाकरम् अग्निसृष्टं करोतु स्वाहा अग्नेः सृष्टगते स्वतः तावतेनां कामानागसमुत्रित्रे स्वाहा अग्नेः स्वाहा अग्नेनादाय स्वाहा अग्नेनपदे स्वाहा प्रजापतये स्वाहा इंद्राय स्वाहा विश्वेभ्यो देवेभ्यो स्वाहा सर्वाभ्यो देवताभ्यो स्वाहा सर्वत्रैवादिष्टं सर्वत्रैवानादिष्टं देवतमस्मै स्वाहा अग्नेः सृष्टगते स्वाहा वास्तुपदे नमो वास्तुपदे स्वाहा इन्मात्मनां इन्दाभूदग्निस्तत्पनरः जातवेदाभिषणे स्वाहा पुनरग्निश्चक्षुरात् पुनेन्द्र बृहस्पति पुनर्म्याश्व्याञ्जक्षात्मक्षो स्वाहा इष्टेभ्य स्वाहा वचननिष्ठेभ्य स्वाहा भेजन्दृष्टै स्वाहा निष्कृत्यै स्वाहा दिवराध्यै स्वाहा देवीभ्य स्वाहा तनूभ्य स्वाहा वृद्धै स्वाहा समृद्धै स्वाहा सर्वसमृद्धै स्वाहा आश्रावितमत्याश्रावितं वषट्कृतमत्यनोक्तञ्चेग्ने अतिरिक्तं कर्मणे क्षीणमग्नपर्वाणि प्रतिनेति कल्पयन् स्वाहा यदोऽस्यसि धीमे स्वाहा समिधसि तेजोस्ते जमेधे स्वाहा यमस्ति धीमे पाहि स्वाहा सूर्यस्ति मे चक्षुर्मे पाहि स्वाहा सोमस्ति मे चित्तं मे पाहि स्वाहा वायोर्धि मे प्राणान् मे पाहि स्वाहा ब्रह्मणो धीमे बुद्धिं मे पाहि स्वाहा सप्तते अग्ने समित सप्तिपा सप्तश सद्धाम प्रियाणि सप्तहोत्राः सप्तधात्वा सन्ति सप्तयो निरावृण स्वागतेन स्वाहा
अग्निर्भुक्तं वेदिर्भुक्तं देवुर्भुक्तं पृथिवीभुक्तं औषधि वनस्पतिं दर्भाश्रेष्ठभुक्तं अग्निजीर्णं वेदिर्जीर्णं देवुर्जीर्णं पृथिवीजीर्णं औषधि वनस्पतिं दर्भाश्रेष्ठेवजीर्णम् समन्तां भयवेशाउतेन समादित्यैरुषिः सम्मरुद्भिः स्वमिन्द्रेण विश्वेभिर्देवेभिरन्तां दिव्यं नभो गच्छति यत्स्वाहा सप्तते अग्ने समिद सप्तेष्वा सप्तश सप्तामप्रियाणि सप्तहोत्राः सप्तधात्वान्ति सप्तयोनिरावणस्वाहुतेन स्वाहा अग्निस्त्रिपदु वेदस्त्रिपदु देवस्त्रिपदु उदयस्त्रिपदु ब्रह्माद्यास्त्रिप्यन्तां मोषधे वनस्पतिं दर्वासेद्यप्यन्तां वेदक्षप्रतामः साक्षीमस्तत्रिप्यन्तां वितेन मुगुस्ताः अनुतेन मुगुस्ताः सस्तेन मुगुस्ताः देवताप्रासाभिः पवित्रं से पवित्रं मे भूयाः स्वाहा पूर्णं से पूर्णं मे भूयाः स्वाहा अक्षतमक्षित्यं समामि देवां दक्षिणतः परिदिमण्यां उत्तरतः परिदिमण्यां सरसधनमसि सर्वान् समूह्य ग्रन्थिं विसृज्य अद्भिः प्रोक्ष आप्यायन्त्वामिति जुहोति आप्यायन्त्वामा भवौषधयो मरुदां प्रषदयश्च दिवं गच्छ ततो नो रुष्टिमेरय स्वाहा शुद्ध्यन्तां देवसदनं भूतस्माते लभते नित्यगं सर्वयज्ञकृतं भवेत् अग्निमारुतयोद्धूतिः आदित्यस्वामो नमः त्र्यायुषं जमदग्नेः कश्यपस्य त्र्यायुषं त्रिदेवानां त्र्यायुषं तन्मे अस्तु त्र्यायुषं दीर्घायुत्वाय बलाय शताय शतं च वर्षसे त्र्यायुषम् भूतिस्माते लभते नित्यगं सर्वयज्ञकृतं भवेत् अग्निमारुतयोद्धूतिः आदित्यः सोमो नमः त्र्यायुषं जमदग्नेः कश्यपस्य त्र्यायुषं त्रिदेवानां त्र्यायुषं तन्मे अस्तु त्र्यायुषं दीर्घायुत्वाय बलाय शताय शतं च वर्षसे त्र्यायुषम् आपोहिष्ठामयो भुवस्थानवूर्जेदादना महेरणायुष्ये योपस्तपदमारतस्तस्य भार्यतेन उषतीरिव मात्रः तस्मारङ्गमापोशिक्ष्यायुमदा आपो जनेयधाजनः यत्येऽग्नेतेजस्विनाहं तेजस्वी भूयासं नित्येऽग्निं तत्त्वस्विनाहं भूयासं नित्येऽग्निहरस्विनाहं हरस्वी भूयासं नैमेधाम्ये प्रजां यज्ञस्वेदोदातु नैमेधाम्ये प्रजां महेन्द्रियेन्द्रियं ददातु नैमेधां मयि प्रजां मयि सूर्योद्राजो दातु विभ्राजमानस्तरसमद्या समावृषभोरोहिताक्षसूर्यो विभस्सन्मनसा अप्नातु वंशमे सदस्यमे ज्ञवदते नमश्च यतेः न्यूनं तस्मै ते पदरेत्तं तस्मै ते नमः बालकदम्बा च तम्बा सत्यहीनं वा पुष्पहीनं वा होत्रहीनं वा वृत्तारुपाग्ने जातवे से भगवान् प्रज्यर्तवो नमः मन्त्रहीनं क्रियाहीनं भक्तिहीनं दासना निकृन्तभया देवान् प्रपूर्णन्तस्मै कायेन वाचा मनसेन्द्रियर्वा वृद्ध्यात्मना वा प्रकृते स्वभावात् करोमीद्य सकलं परस्मै श्रीमन्नारायणायति समर्पयामि ब्रह्मणे नमः सोमाय नमः यथास्थानं प्रवेशयामि अग्निपुरुषाय नमः गुडोभारं निवेदयामि आज्योभारं निवेदयामि अग्निम् आदित्यं परीक्षा सर्वं श्रीभूनीलासमे श्रीनिवासार्पणमस्तु।
పిడికిట తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. సిగ్గుబడి పెండ్లి కూతురు, పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వి